43rd दशकं त्वामेकदा गुरुमरुत्पुरनाथवोढुं गाढाधिरूढ गरिमाणम् अपारयन्ती माता निधाय शयने किमिदं वदेति ध्यायन्ति अचेष्टतगृहेषु निविष्टशङ्का तावत् विदूरम् उपकर्णित घोरघोष व्याजृम्भिपांसु पटली परिपूरिताशः वात्यावपुः सकिल दैत्यवरतृणावतिः आर्ख्यो जहार जनमानस हारिणं त्वाम् उद्दामपांसु तिमिराहत दृष्टिपातेः द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपाल्तमाप्ता माता भवन्तम् अविलोक्य भृशं रुरोद तावत् स दानववरोऽपि च दीनमूर्तिः भावत्कभार परिधारण लूनवेगः सङ्कोचमाप तदनु क्षतपांसु घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णन वशात् उपगम्य गेहं क्रन्दत्सु नन्दमुख गोपकुलेषु दीनः त्वां दानवस्तु अखिल मुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलस्तदनु गोपगणबहिष्टः पाषाणपृष्ठभुवि देहम् आतिथ्यविष्ठं प्रैक्षन्त हाल्त निपतन्तम् अमुष्य वक्षसि अक्षीणमेव च भवन्तम् अलं हसन्तम् ग्रावप्रपात परिपिष्टगरिष्ठदेह भ्रष्टा सुदुष्ट धनुजोपरि दृष्टहासम् आज्ञानम् अम्बुजकरेण भवन्तमेत्य गोपाददुः गिरिवरादिव नीलरत्नम् एकैकमाशु परिगृह्य निकामनन्द नन्दादिगोप परिरब्ध विचुम्बिताङ्गम् आदातु काम परिशङ्कित गोपनारी हस्ताम्बुज प्रपतितं प्रणमो भवन्तम् भूयोऽपि किं नु कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः इत्यादि मातरपितृप्रमुखैः तदानीं सम्प्रार्थितः त्वत् अवनाय विभो त्वमेव वातात्मकं धनुजमेव अहि प्रधुन्वा वातोद्भवान् मम गतान् किमु नो धुनोषि किं वा करोमि पुनः अपि अनिलालयेश निःशेषरोगशमनं मुहुरर्थये त्वाम् 44th दशकं गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्काराः हृद्गतहोरा तत्त्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोदनन्दितात्मा बृन्दिष्टं मानयन् अमुं यमिनां
मन्दस्मितार्द्रम् ऊचे त्वत् संस्कारान् विधातुम् उत्सुकधीः यदुवंश आचार्यत्वात् सुनिभृतम् इदम् आर्यकार्यम् इति कथया गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथम् अस्य नाम कुर्वे सहस्रनाम्नो हि अनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो कृषिधातु नकाराभ्यां सत् आनन्दात्मता खिलाभिलपत् जगत् अघकर्षित्वं वा कथयत् ऋषिः कृष्णनामते व्यतनोत् अन्यांश नामभेदान् व्याकुर्वन् अग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत् त्वाम् अप्रकाशय पित्रे स्निह्यते यः तव पुत्रे मुह्यते स न मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इति अवदत् ते महत्त्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् येष्यति निजबन्धुलोकम् अमलपदं श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गं तरितास्तकृतास्तम् अत्र तिष्ठध्वं हरिः एव इति अनभिलपत् नित्यादित्वाम् अवर्णयत्स मुनिः गर्गेथ निर्गते अस्मिन् नन्दित नन्दादि नन्द्यमानस्त्वं मद्गतम् उद्गत करुणो निर्गमय श्रीमरुत्पुराधीश